श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे सप्तविंशः सर्गः। इन्द्ररावणयुद्धम्। कैलासं लङ्घयित्वाथ दशग्रीवः स रावणः आससादमहातेजाः इन्द्रलोकं निशाचरः। तस्य राक्षससैन्यस्य समन्तादुपयास्यतः देवलोकं ययौ शब्दः मध्यमानार्णवोपमः। श्रुत्वा तु रावणं प्राप्तम् इन्द्रश्चलित आसनात् अब्रवीत् तत्र तान् देवान् सर्वानेव समागतान्। आदित्यान् सवसून् रुद्रान् विश्वांसाध्यान् मरुद्गणान् सज्जीभवत युद्धार्थं रावणस्य दुरात्मनः। एवमुक्तास्तु शक्रेण देवाः शक्रसमायुधि सन्नह्य सुमहासत्त्वाः युद्धश्रद्धा समन्विताः। स तु दीनः परित्रस्तः महेन्द्रो रावणं प्रति विष्णोः समीपमागम्य वाक्यमेतदुवाचः। विष्णो कथं करिष्यामि महावीर्यपराक्रमः असौ हि बलवान् रक्षः युद्धार्थम् अभिवर्तते। वरप्रदानात् बलवान् न खल्वन्येन हेतुना तत्तु सत्यवचः कार्यं यदुक्तं पद्मयोनिना। तद्यथा नमुचिर्वृत्रः बलिर्नरकशम्बरौ त्वद्बलं समवष्टभ्य मया दग्धास्तथा कुरु। न ह्यन्यो देवदेवेश त्वामृते मधुसूदन गतिः परायणं चापि त्रैलोक्ये सचराचरे। त्वं हि नारायणः श्रीमान् पद्मनाभः सनातनः त्वयेमे स्थापिता लोकाः शक्रश्चाहं सुरेश्वरः। त्वया सृष्टमिदं सर्वं त्रैलोक्यं सचराचरं त्वामेव भगवन् सर्वे प्रविशन्ति युगक्षये। तदा चक्ष्व यथा तत्त्वं देवदेव मम स्वयम् अपि चक्रसहायस्त्वं योत्स्यसे रावणं प्रभो। एवमुक्तः स शक्रेण देवो नारायणः प्रभुः अब्रवीन्न परित्रासः कार्यस्ते श्रूयतां च मे। न तावदेष दुष्टात्मा शक्यो जेतुं सुरासुरैः हन्तुं चापि समासाद्य वरदानेन दुर्जयः। सर्वथा तु महत्कर्म करिष्यति बलोत्कटः राक्षसः पुत्रसहितः दृष्टमेतन्निसर्गतः। यत्तु मां त्वम् अभाशिष्टाः युध्यस्वेति सुरेश्वर
नाहं तं प्रतियोत्स्यामि रावणं राक्षसं युधि नाहत्वा समरे शत्रुं विष्णुः प्रतिनिवर्तते दुर्लभश्चैव कामोऽद्य वरगुप्ताद्धिरावणात् प्रतिजाने च देवेन्द्र त्वत्समीपे शतक्रतो भवितास्मि यथास्याहं राक्षसो मृत्युकारणम् अहमेव निहन्तास्मि रावणं सपुरःसरं देवतानन्दयिष्यामि ज्ञात्वा कालम् उपागतम् एतत् ते कथितं तत्त्वं देवराज शचीपते युध्यस्व विगतत्रासः सर्वैः सार्धं महाबला ततो रुद्राः सहादित्याः वसवो मरुतोऽश्विनौ सन्नद्धा निर्ययुस्तूर्णं राक्षसान् अभितः पुरात् एतस्मिन्नन्तरे नादः शुश्रुवे रजनीक्षये तस्य रावणसैन्यस्य प्रयुद्धस्य समन्ततः ते प्रयुद्धा महावीर्याः ह्यन्योन्यम् अभिवीक्ष्य वै सङ्ग्राममेवाभिमुखाः ह्यभ्यवर्तन्त हृष्टवत् ततो दैवतसैन्यानां संक्षोभः समजायत तदक्षयं महासैन्यं दृष्ट्वा समरमूर्धनि ततो युद्धं समभवत् देवदानवरक्षसां घोरं तुमुलनिर्ह्लादं नानाप्रहरणोद्यतम् एतस्मिन्नन्तरे शूराः राक्षसा घोरदर्शनाः युद्धार्थं समवर्तन्त सचिवा रावणस्य ते मारीचश्च प्रहस्तश्च महापार्श्वमहोदरौ अकम्पनो निकुम्भश्च शुकः सारण एव च संह्लादो धूमकेतुश्च महादंष्ट्रो घटोदरः जम्बुमाली महाह्रादो विरूपाक्षश्च राक्षसः सुप्तघ्नो यज्ञकोपश्च दुर्मुखो दूषणः खरः त्रिशिराः करवीराक्षः सूर्यशत्रुश्च राक्षसः महाकायोऽतिकायश्च देवान्तकनरान्तकौ एतैः सर्वैः परिवृतः महावीर्यो महाबलः रावणस्यार्यकः सैन्यं सुमाली प्रविवेशः स दैवतगणान् सर्वान् नानाप्रहरणैः सितैः व्यध्वंसयतु सुसंक्रुद्धः वायुर्जलधरानिव तद्दैवतबलं राम हन्यमानं निशाचरैः प्रणुन्नं सर्वतो दिग्भ्यः सिंहनुन्नामृगा इव एतस्मिन्नन्तरे शूरः वसूनाम् अष्टमो वसुः सावित्र इति विख्यातः प्रविवेश रणाजिरम् सैन्यैः परिवृतो हृष्टः नानाप्रहरणोद्यतैः
त्रासयन् शत्रुसैन्यानि सिंहः क्षुद्रमृगानि वा। तथादित्यौ महावीर्यौ त्वष्टा पूषा च दंसितौ निर्भयौ सह सैन्येन तदा प्राविशतां रणे। ततो युद्धं समभवत् सुराणां सह राक्षसैः क्रुद्धानां रक्षसां कीर्तिं समरेष्वनिवर्तिनाम्। ततस्ते राक्षसाः सर्वे विबुधान् समरे स्थितान् नानाप्रहरणैर्घोरैः जघ्नुः शतसहस्रशः। देवाश्च राक्षसान् घोरान् महाबलपराक्रमान् समरे विमलैः शस्त्रैः उपनिन्युर्यमक्षयम्। एतस्मिन्नन्तरे राम सुमाली नाम राक्षसः नानाप्रहरणैः क्रुद्धः तत्सैन्यं सोऽभ्यवर्तत। सदैवतबलं सर्वं नानाप्रहरणैः सितैः व्यध्वंसयत संक्रुद्धः वायुर्जलधरं यथा। ते महाबाणवर्षैश्च शूलप्रासैः सुदारुणैः हन्यमानाः सुराः सर्वे न व्यतिष्ठन्त संहताः। ततो विद्राव्यमाणेषु दैवतेषु सुमालिना वसूनाम् अष्टमः क्रुद्धः सावित्रो वै व्यवस्थितः। संवृतः स्वैरथानीकैः प्रहरन्तं निशाचरं विक्रमेण महातेजाः वारयामास संयुगे। ततस्तयोर्महायुद्धम् अभवल्लोमहर्षणं सुमालिनो वसोश्चैव समरेष्वनिवर्तिनोः। ततस्तस्य महाबाणैः वसुना सुमहात्मना निहतः पन्नगरथः क्षणेन विनिपातितः। हत्वा तु संयुगे तस्य रथं बाणशतैश्चितं गदां तस्य वधार्थाय वसुर्जग्राह पाणिना। ततः प्रगृह्य दीप्ताग्रां कालदण्डोपमां गदां तां मूर्ध्नि पातयामास सावित्रो वै सुमालिनः। सा तस्योपरि चोल्काभा पतन्तीव बभौ गदा इन्द्रप्रमुक्ता गर्जन्ती गिराविव महाशनिः। तस्य नैवास्ति न शिरः न मांसं ददृशे तदा गदया भस्मतां नीतं निहतस्य रणाजिरे। तं दृष्ट्वा निहतं संख्ये राक्षसास्ते समन्ततः व्यद्रवन् सहिताः सर्वे क्रोशमानाः परस्परम्। विद्राव्यमाणा वसुना राक्षसानावतस्थिरे। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 27 सर्गः।